दशकं 100। अग्रे पश्यामि तेजो निबिडतरकलायावली लोभनीयं पीयूषाप्लावितोऽहं तदनु तदुदरे दिव्यकैशोरवेशं तारुण्यारम्भरम्यं परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतं नारदाद्यैः विलसदुपनिषत् सुन्दरी मण्डलैश्च। नीलाभं कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोऽथं साभिरामं वलयितमुदयच्चन्द्रकैः पिञ्चजालैः। मन्दारसृङ्निवीतं तव पृथुकभरी भारम् आलोकयेऽहं स्निग्धश्वेदोर्ध्वपुण्ड्राम् अपि च सुललितां फालबालेन्दुवीथी। हृद्यं पूर्णानुकम्पार्णवमृदुलहरे चञ्चलत् भ्रूविलासैः आनीलस्निग्धपक्ष्मावळे परिलसितं नेत्रयुग्मं विभूते। सान्द्रच्छायं विशालारुण कमलदलाकारम् आमुग्धतारं कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मय्यनाथे। उत्तुङ्गोलासिनासं हरिमणिमुकुरप्रोलसद्गण्डपाले व्यालोलत्कर्णपाशाञ्चित मकरमणे कुण्डलद्वन्द्वदीप्रम्। उन्मीलदन्तपङ्क्ति स्फुरदरुणतरच्छायबिम्बाधरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे। बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवाळे नोपातां वेणुनाळीं प्रसृतनखमयूकाङ्गुली सङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीथी। उत्सर्पत्कौस्तुभश्री ततिभिररुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं तरलतरसमुद्धिप्रहारप्रदानम्। नानावर्णप्रसूनावली किसलयनीं वन्यमालां विलोललोलम्बां लम्बमानामुरसि तव तथा भावये रत्नमालाम्। अङ्गे पञ्चाङ्गरागैः अतिशयविकसत्सौरभाकृष्टलोकं लीनानेकत्रिलोके वितततिमपि कृशां बिभ्रतं मध्यवल्लीं सक्राश्मन्यस्तप्तोज्ज्वल कनकनिभं पीतचेलं ददानं ध्यायामो दीप्तरश्मि स्फुटमणिरशना किङ्किणी मण्डितं त्वाम्। ऊरु चारु तवोरु घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ। आनम्राणां पुरस्तात् न्यसनधृतसमस्तार्तपाली समुद्घ छायञ्जानुद्वयं च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे। मञ्जीरं मञ्जुनादैः इव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत् प्रणतजनमनो मन्दरोधारकूर्मम्। उत्तुङ्गातामराजन् नकर हिमकर ज्योत्स्नया चाश्रितानां सन्तापद्वान्तहन्त्रीं तत् मनुकळये मङ्गलामङ्गुलीनां। योगीन्द्राणां त्वदङ्गेषु अधिकसुमधुरं मुक्तिबाधां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलम्। नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मी। अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेताः स्तोत्रं चैतः सहस्रोत्तरम् अधिकतरं त्वत्प्रसादाय भूयात्। द्वेधा नारायणीयं श्रुतिषु च जनुष स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम्। सान्द्रानन्दावबोधात्मकमनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। आनन्दचिन्मयने शरणं। श्रीपोन्नुगुरुवायूरप्पने शरणं। चोठानिक्कर भगवति अम्मये शरणं। नारायणाखिल गुरो भगवन् नमस्ते। योगेश्वरा अखिल गुरो भगवन् नमस्ते।